प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतोर्ये सङ्घे राज्ञां च मञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेशो रङ्गद्वारं गतो भोः कुपितकुवलया पीडनागावलीढं पापिष्ठापेहि मार्गाद् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोताद् अधिकजवजुषा हस्तिना गृह्यमाणा केलीमुक्तोऽथ गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्याली यथास्त्वं चरणभुवि पुनर्निर्गतो वल्कुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापत्य भूमौ पुनरभिपततः तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गेरभसहृतमनोलोचन वीक्ष्य लोकाः हंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गनाः नो यशोदा नो धन्ये क्षणास्मस्त्रिजगति वयमेवेति सर्वे शंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनैस्तावदावेदितो भूः दृष्ट्वा त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि क्षाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामञ्चाभिपेदे झटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षणविविधरणान्यासतां तत्र चित्रं मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् हाधिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मणविगलदसुं पोथयामासिथोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमतहलिना नष्टशिष्टैर्दधावे कंसः संवार्य तोर्यं खलमतिरविदन् कार्यम् आर्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषद्दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्गदो सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायोज्यं त्वद्वधोत्था परमपरमियं वासनाकालनेमेः तद्भ्रात्रो नष्टपिष्ट्वा द्रुतमतः पितरौ सन्नमन् उग्रसेनं कृत्वा राजानम् उच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवममरगुरोराप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धिमे सर्वरोगान् गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना
सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगाः नादयन् पाञ्चजन्यम्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।